ஸ்ரீமன் நாராயணியம் தசகம் எழுவது சுதர்ஷன ஷாப மோக்ஷக ஷங்க சூடவதக ச சுதர்ஷனனின் ஷாப விமோச்சனமும் சங்க ஷங்கச்சூடவதமும் அரிஷ்டவதமும் ஸ்ரீஹரையே நமக గోపికా జీవన స్మరణం గోవింద గోవింద గోవిందయిరసా రమిత కదాపి పురమంబిక కమితురంబిక పురమంబి సమేత్య భవతా సమం నిశి నిషేవ్య దివ్యోత్సవం सुखम् सुषुपुरग्रसीद् व्रजपमुग्रणागस्तदा समुन्मुखमतोल्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहिति तैः तदा खलु पदा भवान् समुपगम्यपस्पर्शतम् बभौ स च निजाम् तनुम् समुपसाद्य वैद्यादरीम् सुदर्शनधर प्रभो ननु सुदर्शनाक्योऽस्म्यकम् मुनीन् क्वचिदपाखसम् तैः माम् यदुर्वाखसम् अमलताम् गतोऽस्मीत्यसौ स्तुवन् निजपदम् ययौ व्रजपदम् च कदापि कलु सीरिना विकरति त्वयि स्त्रीजनैः जहारदनदानुग सकिलशङ्खचूडो बलाः अतिद्रुतमनुद्रुत स्वमतमुक्त नारीजनम् रुरोजितशिरोमणिम् हलभृते च तस्य ददाः दिनेषु च सुहृज्जनैः सखवणैषु लीला परम् मनो भवमनोहरम् भवन्तमरीदृशाम् अमृतपारणादायिनम् विचिन्त्य किमुना लपन् विरहता पिता गोपिकाः भोजराजभृतकस्त्वत कश्चेत् कष्ट दुष्टपत निष्ठुराकृतिरपष्टुनिनादस्तिष्ठते स्म भवते वृषरूपी शाक्वरोत जगति धृतिकारी मूर्तिमेष बृहतीम् प्रददानक पङ्क्तिमाशु परिगूर्ण्य निधिमवाप सङ्गृहय्य रभसादभियन्तम् भद्ररूपमपि दैत्यमभद्रम् मर्दयन्न मदयः सुरलोकम् चित्रमद्य भगवन् वृषगाता सुस्ति राजनि वृषस्तिरुर्व्याम् वर्धते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परि धावत दूरम् वीक्ष्यतामयमिकोक्ष मिकोक्ष विभेदी इत्तमातखसितैः सख गोपैः गेहगस्त्वमववात पुरेश श्रीहरये नमः गोपिका ജീവനസ്മരണം ഗോവിന്ദ ഗോവിന്ദ